मित्रों, संतान गोपाल स्तोत्र भगवान कृष्ण को समर्पित बेहद प्रभावशाली स्तोत्र है। संतान गोपाल का पाठ के फलस्वरूप निसंतान दंपति शीघ्र ही अपने घर में बच्चे की किलकारियां सुन सकती है। संतान गोपाल स्तोत्र पढ़ने से निसंतान दंपति को निश्चित ही संतान की प्राप्ति होती है। संतान प्राप्ति में आ रही सारी समस्याएं दूर होती हैं और मनचाही संतान की प्राप्ति होती है। अगर गर्भावस्था के समय संतान गोपाल पाठ किया जाए तो होने वाली संतान बुद्धिमान, तेजस्वी, यशस्वी, स्वस्थ और दीर्घायु होती है। यह स्तोत्र पाठ करने वाले दंपति की संतान को हर बुरी बला से बचाता है। संतान की विद्या और कैरियर में आ रही समस्याओं को भी यह दूर करता है। अतः हम सभी को संतान गोपाल स्तोत्र का नित्य प्रतिदिन पाठ करना चाहिए या इसे सुनना चाहिए। तो चलिए हम संतान गोपाल स्तोत्र को सुनते हैं। श्री गणेशाय नमः। अथ श्री संतान गोपाल स्तोत्रम्। संतान गोपाल स्तोत्रम्। श्रीसं कमल पत्राक्ष देवकी नंदनं हरिं सुत संप्राप्ते कृष्णं नमामि मधुसूदनं। नमाम्यहं वासुदेवं सुत संप्राप्ते हरिं यशोदाहं बालं गोपालं नन्दनन्दनम्। अस्माकं पुत्रलाभाय गोविन्दं मधुवन्दितं नमाम्यहं वासुदेवं देवकी नन्दनं सदा। गोपालं डिम्बकं वन्दे कमलापतिमच्युतं पुत्रसम्प्राप्ते कृष्णं नमामि यदुपुड्भवं। पुत्रकामेष्टिफलदं कञ्जाक्षं कमलापति देवकी नन्दनं वन्दे सुतसम्प्राप्ते मम। पद्मापते पदानेत्रं पदानाभं जनार्दनं देहि मे तनयं शिष वासुदेव जगत्पते। यशोदाङ्कगतं बालं गोविन्दं मुनिवन्दितम् अस्माकं पुत्रलाभाय नमामि श्रीशमच्युतं। श्रीपते देव देवेश दीनार्तिहरणाच्युतं गोविन्द मे सुतं देहि नमामि त्वा जनार्दन। भक्तकामादय गोविन्द भक्तरक्ष शुभप्रद देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। रुक्मणीनाथ सर्वेश देहि मे तनयं सदा। भक्तमन्दार पद्माक्ष त्वामहं शरणं गतः। देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। वासुदेव जगद्वन्द श्रीपते पुरुषोत्तम देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कज्जाक्ष कमलानाथ परकारुणिकोत्तकं देहि मे तनयं कृष्ण त्वामहं शरणं गतः। लक्ष्मीपते पद्मनाभ मुकुन्द मुनिवन्दित देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कार्यकारणरूपाय वासुदेवाय ते सदा नमामि पुत्रलाभार्थ सुखदाय बुधाय ते। राजीवनेत्र श्रीराम रावणारे हरे कवे तुभ्य नमामि देवेश तनयं देहि मे हरे। अस्माकं पुत्रलाभाय भजामि त्वा जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गते। श्रीमानी निमाचोर गोपीवस्त्रापहारक देहि मे तनयं कृष्ण वासुदेव जगत्पते। अस्माकं पुत्र संप्राप्ति कुरुस्व युदुनन्दन रामापते वासुदेव मुकुन्द मुनिवन्दित। वासुदेव सुतं देहि तनयं देहि माधव पुत्र मे देहि कृष्ण वत्स देहि महाप्रभु। डिम्बकं देहि कृष्ण आत्मजं देहि राघव भक्तमन्दार मे देहि तनयं नन्दनन्दन। नन्दनं देहि मे कृष्ण वासुदेव जगत्पते कमलनाथ गोविन्द मुकुन्द मुनिवन्दित। अन्यथा शरणं नास्ति त्वमेव शरणं मम सुतं देहि श्रियं देहि श्रियं पुत्र प्रदेहि मे। यशोदानास्तन्यापानं पीबतं यदुनन्दन वन्देऽहं पुत्रलाभार्थ कपिलाच्छ हरिणं सदा। नन्दनन्दन देवेश नन्दनं देहि मे प्रभो रमापते वासुदेव जियं पुत्र जगत्पते। पुत्र श्रियं श्रियं पुत्र पुत्र मे देहि माधव अस्माकं दीनवाक्यस्य अवधारय श्रीपते। गोपाल डिम्ब गोविन्द वासुदेव रमापते अस्माकं डिम्बकं देहि श्रियं देहि जगत्पते। मद्वाच्छितफलं देहि देवकीनन्दनाच्युत मम पुत्रार्थितं धनं कुरु स्वयदुनन्दन। याचेऽहं त्वा श्रियं पुत्र देहि मे पुत्रसम्पद भक्तचिन्तामणे राम कल्पवृक्ष महाप्रभो। आत्मजं नन्दनं पुत्र कुमारडिम्भकं सुतम् अर्भकं तनयं देहि सदा मे रघुनन्दन। बबन्दे सन्तालगोपाल माधव भक्तकामदम् अस्माकं पुत्रसम्प्राप्ते सदा गोविन्दमुच्यतम्। ओङ्कारयुक्त गोपाल श्रिययुक्ते यदुनन्दनं क्लींयुक्त देवकी पुत्रं नमामि यदुनायकम्। वासुदेव मुकुन्देशं गोविन्द माधवाच्युत देहि मे तनयं कृष्ण रमानाथ महाप्रभु। राजीवनेत्र गोविन्द कपिलाच्छ हरे प्रभु समस्त काम्य वर देहि देहि मे तनयं सदा। अब्जपदानिभं पद्म वृन्दरूप जगत्पते देहि मे वरसुत्पुत्रं रमानायक माधव। नन्दपालधरापाल गोविन्दं यदुनन्दनं देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। दासमन्दार गोविन्द मुकुन्द माधवच्युत गोपाल पुण्डरीकाक्ष देहि मे तनयं श्रियम्। यदुनायक पद्मेश नन्द गोपवधूसुत देहि मे तनयं कृष्ण श्रीधर प्रणनायक। अस्माकं वाजिछतं देहि देहि पुत्र रामते भगवान् कृष्ण सर्वेश वासुदेव जगत्पते। रमा हृदय संभार सत्यभामा मानप्रिय देहि मे तनयं कृष्ण रुक्मणी वल्लभो प्रभो। चन्द्रसूर्याक्ष गोविन्द पुण्डरीकाक्ष माधव अस्माकं भाग्यसत्पुत्रं देहि देव जगत्पते। कारुण्यरूप पद्माक्ष पद्मनाभ समर्चति देहि मे तनयं कृष्ण देवकी नन्दनन्दनं। देवकी सुत श्रीनाथ वासुदेव जगत्पते समस्त काम फल देहि देहि मे तनयं सदा। भक्तमन्दार गम्भीर शङ्कराच्युत माधव देहि मे तनयं गोप बालवत्सल श्रीपते। श्रीपते वासुदेवेश देवकी प्रियनन्दन भक्तमन्दार मे देहि तनयं जगतां प्रभु। जगन्नाथ रामनाथ भूमिनाथ दयानिधि वासुदेव सर्वेश देहि मे तनयं प्रभो। श्रीनाथ कमलपत्राक्ष वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दासमन्दार गोविन्द भक्तचिन्तामणे प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। गोविन्द पुण्डरीकाक्ष रामनाथ महाप्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। श्रीनाथ कमलपत्राक्ष गोविन्द मधुसूदनं मत्पुत्रफलसिद्ध भजामि त्वा जनार्दन। स्तनं पीबतं जननी मुखाम्बुजं विलोक्यं मन्दस्मितमुजाण्डुलं पृश्यन्त तन्मस्य मङ्गुलिभिः वन्दे यशोदाभुक्तमुकुन्दनं। याचेऽहं पुत्रसन्तानं भवन्तं पद्मलोचन देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अस्माकं पुत्रसम्पत्ते चिन्तयामि जगत्पते शीघ्रमे देहि दातव्यं भवता मुनिवन्दित। वासुदेव जगन्नाथ पीबते पुरुषोत्तम कुरु मा पुत्रदत्तं च कृष्णदेवेन्द्रपूजित। कुरु मां पुत्रदत्तं च यशोदा प्रियनन्दन महां च पुत्रसन्तान। दातव्यं भवता हरे। वासुदेव जगन्नाथ गोविन्द देवकीसुत देहि मे तनयं राम कौसल्या प्रियनन्दन। पद्मपत्राक्ष गोविन्द विष्णो वामन माधव देहि मे तनयं सीता प्राणनायक राघव। कज्जाक्ष कृष्ण देवेन्द्र मंडली मुनिवंदित लक्ष्मणाग्रज श्रीराम देहि मे तनयं सदा। देहि मे तनयं राम दशरथ प्रियनंदन सीतानायक कज्जाक्ष मुचकुंद वरप्रद। विभीषणस्य या लंका प्रदत्ता भवता पुरा अस्माकं तत्प्रकारेण तनयं देहि माधव। भवदीयपदाम्भोजे चिन्तायामि निरन्तरं देहि मे तनयं सीता प्राणवल्लभ राघव। राम्यमत्काम्यवरद पुत्रोत्पत्तिफलप्रद देहि मे तनयं श्रीश कमलामानसवन्दित। राम राघव सीतेश लक्ष्मणानुज देहि मे भाग्यवत् पुत्र सन्तानं दशमथात्मज श्रीपते। देवकी गर्भ संजात यशोदा प्रियनंदन देहि मे तनयं राम कृष्ण गोपाल माधव। कृष्ण माधव गोविंद वामनाच्युत शंकर देहि मे तनयं श्रीश गोपबालक नायक। गोपबाल महाधन्य गोविंदाच्युत माधव देहि मे तनयं कृष्ण वासुदेव जगत्पते। दिशतु दिशतु पुत्रं देवकी नन्दनोऽयं दिशतु दिशतु शीघ्रं भाग्यवत् पुत्रलाभमम्। दिशतु दिशतु शिशो राघवो रामचन्द्रो दिशतु दिशतु पुत्रं वंशविस्तारहेतुः। दीयतां वासुदेवेन तनयो मत्प्रियः सुत कुमारो नन्दनः सीता नायकेन सदा मम। राम राघव गोविंद देवकी सुत माधव देहि मे तनयं श्रीश गोपबालक नायक। वंशविस्तारकं पुत्रं देहि मे मधुसूदनं सुतं देहि त्वामहं शरणं गत। मामभीष्टसुतं देहि कंसारे माधवाच्युत सुतं देहि त्वामहं शरणं गत। चन्द्रार्ककल्पपर्यन्त तनयं देहि माधव सुतं देहि त्वामहं शरणं गत। विद्यावन्तं बुद्धिमन्तं श्रीमतं तनयं सदा देहि मे तनयं कृष्ण देवकी नन्दनं प्रभु। नमामि त्वा पदानेत्र सुतलाभाय कामदं मुकुन्दं पुण्डरीकाक्ष गोविन्दं मधुसूदनं। भगवान कृष्ण गोविंद सर्वकामफलप्रद देहि मे तनयं स्वामी त्वामहं शरणं गत। स्वामी त्वं भगवन् राम कृष्ण माधव कामद देहि मे तनयं नित्यं त्वामहं शरणं गत। तनयं देहि गोविंद कज्जाक्ष कमलापते सुतं देहि त्वामहं शरणं गत। पद्मापत्ते पदानेत्र पद्युम्न जनकं प्रभु सुतं देहि त्वामहं शरणं गत। शङ्खचक्र गदा खड्ग सारणाणे रामापते देहि मे तनयं कृष्ण त्वामहं शरणं गत। नारायण रमानाथ राजीवपत्रलोचन सुतं देहि देवेश पदा पद्मानुवन्दित। राम राघव गोविंद देवकीवरनन्दन रुक्मणीनाथ सर्वेश नारदादिसुराचित। देवकीसुत गोविंद वासुदेव जगत्पते देहि मे तनयं श्रीश गोपबालक नायक। मुनिवन्दित गोविंद रुक्मणी वल्लभ प्रभो देहि मे तनयं कृष्ण त्वामहं शरणं गत। गोपिकार्जित पल्लेज मन्दासाक्त मानसस् देहि मे तनयं कृष्ण त्वामहं शरणं गत। रामा हृदय पल्लेज लोलमाधव कामद ममाभीष्टसुतं देहि त्वामहं शरणं गत। वासुदेव रमानाथ दशानां मङ्गलप्रद देहि मे तनयं कृष्ण। त्वामहं शरणं गतः। कल्याणप्रद गोविन्द मुरारी मुनिवन्दित देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रप्रद मुकुन्देश रुक्मणी वल्लभ प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुण्डरीकाक्ष गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दयानिधे वासुदेव मुकुन्द मुनिवन्दित देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रसम्पत्प्रदातारं गोविन्द देवपूजितं वन्दामहे सदा कृष्णं पुत्रलाभप्रदायिनम्। कारुण्यनिधये गोपी वल्लभाय मुरारे नमस्ते पुत्रलाभार्थ देहि मे तनयं विभो। नमस्तस्मै रमेशाय रुक्मणी वल्लभाय ते देहि मे तनयं श्रीश गोपबालकनायक। नमस्ते वासुदेवाय नित्यश्रीकामुकाय च पुत्रदाय च सम्प्रेन्द्र सायने रङ्गसायने। रङ्गसायने रमानाथ मङ्गलप्रदमाधव देहि मे तनयं श्रीश गोपबालकनायक। दासस्य मे सुतं देहि दीनमन्दार राघव सुतं देहि पुत्र देहि रमापते। यशोदातनयाभीष्ट पुत्रदानरतः सदा देहि मे तनयं कृष्ण त्वामहं शरणं गतः। मादिष्टदेव गोविन्द वासुदेव जनार्दन देहि मे तनयं कृष्ण त्वामहं शरणं गतः। नीतिमान् धनवान् पुत्रो विद्यावांश्च प्रजायते भगवन्त्वपायायी च वासुदेवेन्द्र पूजितः। यः पठेन पुत्रशतकं सोऽपि सत्पुत्रवान् भवेत् श्रीवासुदेव कथितं स्तोत्ररत्नसुखाय च। जपकाले पठे नित्यं पुत्रलाभं धनश्रियम् ऐश्वर्ये राजसम्माने सद्यो याति न संशय। इति सन्तान गोपाल स्तोत्रम्।